महारावे सर्वशत्रु भयंकरी। भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते। जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलाजीवन्तकारिणी। धृतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते। सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला। मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे। मूढत्वं चाहर देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी। तारे ताराधिनास्तास्ये त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठेन्नरः। षड्मासैः सिद्धिमाप्नोति नात्र कार्यं विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम्। विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः। तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि संग्रामे जाड्ये धाने तथा भये। या इदं पठति श्रोतं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति नीलसरस्वती श्रोतं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रु भयंकरी। भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते। जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलाजीवन्तकारिणी। धृतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते। सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला। मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे। मूढत्वं चाहर देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी। तारे ताराधिनास्तास्ये त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठेन्नरः। षड्मासैः सिद्धिमाप्नोति नात्र कार्यं विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम्। विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्।
इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि संग्रामे जाड्ये धाने तथा भये। या इदं पठति श्रोतं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति नील सरस्वती श्रोतं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रु भयङ्करी। भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते। जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलाजीवन्तकारिणी। धृतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते। सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला। मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे। मूढत्वं चाहर देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी। तारे ताराधिनास्थास्ये त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठेन्नरः। षड्मासैः सिद्धिमाप्नोति नात्रा कार्यं विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम्। विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि संग्रामे जाड्ये धाने तथा भये। या इदं पठति श्रोतं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति नील सरस्वती श्रोतं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रु भयङ्करी। भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते। जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलाजीवन्तकारिणी। धृतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते। सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला। मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः।
उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे। मूढत्वं चाहर देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी तारे ताराधनास्तास्ये त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठे नरः। षड्मासैः सिद्धिमाप्नोति नात्रा कार्यं विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम्। विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः। तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि संग्रामे जाड्ये धाने तथा भये। या इदं पठति श्रोतं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति नीलसरस्वती श्रोतं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रु भयङ्करी। भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते। जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलाजीवन्तकारिणी। धृतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते। सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला। मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे। मूढत्वं चाहर देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी तारे ताराधनास्तास्ये त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठे नरः। षड्मासैः सिद्धिमाप्नोति नात्रा कार्यं विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम्। विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः। तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि संग्रामे जाड्ये धाने तथा भये। या इदं पठति श्रोतं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति नीलसरस्वती श्रोतं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रु भयङ्करी। भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्।
ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलाजीवन्तकारिणी धृतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं चाहर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी तारे ताराधिनास्तास्ये त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठेन्नरः षड्मासैः सिद्धिमाप्नोति नात्र कार्यं विचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडायां वापि संग्रामे जाड्ये धाने तथा भये या इदं पठति श्रोतं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत् इति नीलसरस्वती श्रोतं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रुभयङ्करे भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलाजीवन्तकारिणी धृतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं चाहर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी तारे ताराधिनास्तास्ये त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठेन्नरः षड्मासैः सिद्धिमाप्नोति नात्र कार्यं विचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते
पीडायां वापि सङ्ग्रामे जाड्ये धाने तथा भये। या इदं पठति श्रोतं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति नीलसरस्वती श्रोतं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रु भयङ्करी। भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते। जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलाजीवन्तकारिणी। धृतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते। सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला। मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे। मूढत्वं चाहर देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी। तारे ताराधिनास्थास्ये त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठेन्नरः। षड्मासैः सिद्धिमाप्नोति नात्रा कार्यं विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम्। विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः। तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडायां वापि सङ्ग्रामे जाड्ये धाने तथा भये। या इदं पठति श्रोतं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्। इति नीलसरस्वती श्रोतं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रु भयङ्करी। भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते। जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलाजीवन्तकारिणी। धृतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते। सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला। मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे।
मूढत्वं चाहर्देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी तारे ताराधनास्तास्ये त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठेन्नरः षड्मासैः सिद्धिमाप्नोति नात्रा कार्यं विचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडायां वापि संग्रामे जाड्ये धाने तथा भये या इदं पठति श्रोतं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत् इति नीलसरस्वती श्रोतं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रु भयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलाजीवन्तकारिणी धृतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं चाहर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी तारे ताराधनास्तास्ये त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठेन्नरः षड्मासैः सिद्धिमाप्नोति नात्रा कार्यं विचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडायां वापि संग्रामे जाड्ये धाने तथा भये या इदं पठति श्रोतं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत् इति नीलसरस्वती श्रोतं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रु भयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् ॐ सुरासुरार्चिवे देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम्
जटाजूटसमायुक्ते लोलाजीवन्तकारिणि धृतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डरूपे नमोऽस्तुते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रूं ह्रूं कामये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं चाहर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वद्वद्वन्दिते करुणामयी तारे ताराधिनास्तास्ये त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दश्यं नवम्यन्या पठेन्नरः षड्मासैः सिद्धिमाप्नोति नात्र कार्यं विचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं श्रोतं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडायां वापि संग्रामे जाड्ये धाने तथा भये या इदं पठति श्रोतं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रां प्रदर्शयेत्